नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। मान्याः कुलपति महोदयाः, अनेन कार्यक्रमेण साकं सम्बद्धाः सर्वे विद्वांसः सर्वाः विदुष्यश्च। मम वक्तव्यस्य प्रारम्भात् प्राक् अहं सर्वेषां कृते मत्पक्षतः स्वागतम् अभिवादनं च विनिवेदयामि। मत्कृते एतादृशे कार्यक्रमे सम्पर्कं साधयितुं यः अवसरः प्रदत्तः तदर्थं कुलपतिमहोदयानां समीपे अहं मम कार्तज्ञं विनिवेदयामि। मत्कृते एकः विषयः निर्दिष्टो वर्तते, विधिविज्ञानस्य वैदिकः आधारः। वस्तुतः अयं विषयः त्रीणि शास्त्राणि आश्रित्य प्रवर्तते। प्रथमं भवति वेदः, द्वितीयं भवति धर्मशास्त्रं, तृतीयं भवति मीमांसादर्शनम्। एतानि त्रीणि शास्त्राणि उपजीव्य विधिविज्ञानस्य विचारपरिसरः प्रवर्तते। विधिविज्ञानम् इत्युक्ते कः अयं विषयः? अस्मिन् विषये कश्चन संशयः जायते। वस्तुतः विधिस्तु मीमांसादर्शनस्य विचार्य विषयः। मीमांसादर्शने विचार्य विषयः यः विधिः, स विधिः वैदिकविषयः। देवतानाम् उद्देश्येन द्रव्यस्य त्यागः यदा क्रियते तदानीम् अनुष्ठीयमानः कश्चन प्रयोगः विधिपदेन व्यपदिश्यते। अयं विधिः चोदनापदेन ज्ञायते मीमांसादर्शने वैदिकवाङ्मये च। अस्याः विधेः नामान्तरं भवति उपदेश एवं च नामान्तरं भवति चोदना। कुमारिलभट्टस्य श्लोकवार्तिके एकं पद्यमस्ति, चोदना चोपदेशश्च विधिश्चैकार्थवाचिनः। किन्तु स्मृतौ यदा अयं विषयः आगच्छति, अर्थात् धर्मशास्त्रे अयं विषयः यदा आगच्छति तदानीं लोकानाम् उद्देश्येन द्रव्यत्यागः जो भवति जागः, स जागः देवतोद्देश्येन द्रव्यत्यागेन जायमानात् जागात् कश्चन भिन्नः। देवतोद्देश्येन द्रव्यत्यागद्वारा यः जागः सम्पद्यते तस्य जागस्य फलं भवति स्वर्गः। किन्तु विधिविज्ञान विषये धर्मशास्त्रे जो विषयः आगच्छति स विषयः ऐहिकमङ्गलम्। अतः एकं पारलौकिकं मङ्गलम्, एकम् ऐहिकं मङ्गलं। पारलौकिकं मङ्गलं भवति स्वर्गः एवं च ऐहिकं मङ्गलं भवति सुस्थजीवनयात्रा। सुस्थजीवनयात्रा निमित्तं यः विधिः अनुश्रियते तस्य विधेः स्वरूपं प्रयोगः विचारश्च धर्मशास्त्रे प्रवर्तते। अतः धर्मशास्त्रे जो विषयः विद्यते विधि, वेदे जो विषय वर्तते विधि, मीमांसायां च वर्तते जो विषयः विधिः, एतेषां त्रयाणां वस्तुतः सामञ्जस्यमस्ति। उद्देश्यं भवति सुखं, पारलौकिकं सुखम्, ऐहिकं च सुखं। यदा द्विविधं सुखं भवति तदा भवति वैदिकः विधिः। यदा केवलं पारलौकिक सुखं भवति तदानीं भवति मीमांसाशास्त्रीय विधि। यदा ऐहिक सुखस्य कृते कश्चन विधिः प्रवर्तते स भवति धर्मशास्त्रीय विधिः। इदानीम् अस्माभिः यः विषयः विचार्यते तस्मिन् विषये धर्मशास्त्रे प्रतिपादितः यः विधिः तस्य विज्ञानं किमिति इति विचार्यते। अस्य विज्ञानस्य कः वैदिकः आधारः इति अस्माभिः ज्ञातुं शक्येत। प्रथमतः अयं विषयः द्विविधः प्रवर्तते।
जहाँ विधि विज्ञानीय विषयः स विधि विज्ञानीय विषयः द्विधा विभज्यते। एकः भवति शासनीय विधि, एकः भवति विचारणीय विधि। विचार विभागीय विधि, शासन विभागीय विधि। शासन विभागीय विधि सर्वथा राजधर्म पदेन उच्यते। विचार विभागीय विधि यदि वा राजधर्म पदेन उच्यते तथापि शासनापेक्षया अस्य पार्थक्यात् हेतु अयं विधि एकः भिन्नः विधि इति उच्यते। कुतो शासनीय विधौ वस्तुतः राज्ञः निष्पत्तिः चूडान्ता, किन्तु विचार विषये राज्ञः निष्पत्तिः चूडान्ता न भवति। अत्र शास्त्र निर्णयः चूडान्तः, लोक निर्णयः चूडान्तः। शासकः वा राजा केवलं तस्य कार्यन्वयनं विधत्ते। अतः अस्य विज्ञानस्य कश्चन शास्त्रीयः वैदिकः आधारः विद्यते। अयं विषयः अस्माभिः विवेचयिष्यते। प्रथमतः अयं विषयः आगच्छति उपनयनवर्षे वयसि सन्तानस्य उपनयन संस्कारः कर्तव्यः, किन्तु अस्य तथा काचित् भिन्ना विद्यते। वस्तुतः वेदेन साकम् अस्य विरोधो नास्ति, किन्तु वैदिक विषयस्य विश्लेषणं विधाय धर्मशास्त्रकारैः अयं विषयः द्विधा निश्चीयते। वस्तुतः अष्टमवर्षे क्रियेत, अतः जीवः भूमिष्ठः भवति। जन्मकालात् आरभ्य तस्य वस्तुतः न्यूनतम विवाहयोग्य वयः भवति 12 वर्षम्। एवं च एकः पुत्रसन्तानः यदि कुर्यात् वयसि स विवाहं कुर्यात्। अतः विधिविज्ञानानुसारं विधिना अयं विषयः निश्चीयते यत् 12 वर्षे वयसि कन्यायाः विवाहः प्रारभ्यते। वस्तुतः 30 वर्षे वयसि एकस्य पुत्रस्य विवाहार्थम् अन्तिमं वयः निश्चीयते। अयं विषयः अस्माभिः वेदे प्राप्यते। तृतीय विषयः अस्माभिः विधिविज्ञानार्थं निश्चीयते यत् शासनम् एवं च विचारः। अयं विधः जः राजधर्मः स राजधर्मः शासनविषयः विचारविषयश्च। शासनविषयः आचाराध्याये अन्तर्भवति, विचारविषयः व्यवहाराध्याये अन्तर्भवति। व्यवहाराध्याये वस्तुगत्या आचरणविषयः, किन्तु आचार विषयः राजधर्मविषये। शासन सर्वस्मिन् समये आचारानुसारं, विचारः सर्वथा आचरणानुसारम्। आचरणयोर्मध्ये कश्चन भेदो विद्यते। आचारः सर्वथा पारम्परिकः, आचरणं सर्वथा तात्कालिकं। पारम्परिक तात्कालिकयोर्मध्ये तात्कालिकं यत् आचरणं तत् बलवत् इति कृत्वा विचारविभागः सर्वथा तात्कालिक आचरणानुसारेण भवति। एवं च शासनं सर्वथा पारंपरिक आचारानुसारेण भवति। अयं विषयः अस्माभिः अनेन प्रकारेण प्राप्यते। यदा शासनीय विधि तत्र आचारस्य प्राबल्यं, यदा विचारणीय विधिः तत्र आचरणस्य प्राधान्यं। विधिविज्ञानस्य इदं भवति द्वितीयं मर्म। तृतीय विषयः अस्माभिः प्राप्यते वस्तुतः उत्तराधिकार विषये। उत्तराधिकार प्रसंगे अस्माभिः विधि विषयः इत्थं प्राप्यते। पुत्रः सर्वथा पितुः मातुश्च उत्तराधिकारी भवति, किन्तु किमर्थं पुत्र श्रूयते? इदानीं उत्तराधिकार विषयः प्रारभ्यते। उत्तराधिकारे
अस्माभिः अधिकारी पुरुषः भवति स पूर्वपुरुषेण साकं संबंधं संस्थाप्य वर्तते। पूर्वपुरुषस्य जः संबंधी स एव उत्तराधिकारी भवति। किन्तु पूर्वपुरुषस्य यदा बहवः सम्बन्धिनः भवन्ति तत्र यस्य निकटतम सम्बन्धः विद्यते स एव उत्तराधिकारी भवितुमर्हति। यावन्तः कुटुम्बसदस्याः भवन्ति सर्वेषु कुटुम्बसदस्येषु यः पुत्रः स एव निकटतम सम्बन्धी भवति। कुतः मनुष्यस्य निकटतम सम्बन्धी भवति आत्मा। यदि वा संसारे अनेके सन्ति सर्वेषाम् अपेक्षया आत्मनः सम्बन्धः ज्ञायान्, किन्तु यः आत्मा मनुष्यस्य हृदये अन्तः विद्यते स आत्मा अत्यन्तं निकटवर्ती, तदपेक्षया अपरे सर्वे दूरवर्तिनः भवन्ति। किन्तु आत्मा वै पुत्रनामासि इति कथनेन सारम् इति श्रुत्यनुसारं पुत्रः स्व आत्मनः प्रतिभुः भवति। अतः यदि कश्चन जनः म्रियते तस्य मरणात् अनन्तरं तस्य निकटवर्ती सदस्यः भवति पुत्रः, निकटवर्ती सम्बन्धी भवति पुत्रः, स एव पुत्रः पितुः सम्बन्धेन उत्तराधिकारी भवति स प्रथमः। एतदर्थम् उच्यते एक एव रसपुत्र पितृस्य वसुनः प्रभु। विधिविज्ञानस्य अयं यः विषयः अस्य मुख्यः आधारः भवति आत्मा वै पुत्रनामासि। यदा कश्चन जनः उपनयनानन्तरं विवाह संस्कारेण संस्कृतो भवति। विवाह संस्कारे चतुर्थे दिवसे जहाँ अग्निः आहीयते तस्मिन् अग्नौ अग्निहोत्र कर्म प्रारभ्यते। आजीवनम अग्निहोत्र यावज्जीवम अग्निहोत्रम जुहुयात्। प्रतिदिनम एकः गृहस्थः तस्मिन् अग्नौ अग्निहोत्र कर्मणि निखिलं द्रव्यं त्यजति। प्रात्यहिकम एतत् कर्म यदा पतिपत्न्योर्मध्ये दंपत्योर्मध्ये ज कश्चन जनः प्रथमतया म्रियते स पतिर्भवतु अथवा पत्नी भवतु तस्मिन् अंत्येष्टि संस्कारः क्रियते। यदि पतिः अग्रे म्रियते तर्हि तस्मिन् अग्नौ तस्य अंतिम संस्कारः क्रियते। यदि पत्नी अग्रे म्रियते तर्हि पत्न्याः अपि अंतिम संस्कारः क्रियते। देवतायाः यदि द्रव्यत्यागः क्रियते, जः देवतायाः उद्देश्येन द्रव्यत्यागं प्रारभ्यते, यज्ञ द्रव्यत्यागरूपक कर्म समापयति। यदि कश्चन जनः विवाहस्य स एव आत्मा, अतः पितुः उत्तराधिकारी रूपेण पितुः असमाप्तं यत्र अग्निहोत्रादिकं कर्म अंत्येष्टि संस्कारे तस्य समापनं क्रियते। अतः अयं विधिविषयः यः उच्यते, अयं विधिविषयः यथा अग्नौ क्रियते तथैव च सांसारिक धन प्रसंगेपि अयं विषयः आगच्छति। पितुः जः अग्नि यदि पुत्रस्य स अग्नि तर्हि पुत्रस्य पुत्रकर्तृक पितृधन प्राप्तिः भवति एकः वैधानिक विषयः। अस्य वैधानिकस्य विषयस्य मुख्यः आधारः भवति वेदः, यत्र विद्यते आत्मा वै पुत्रनामासि। अनन्तरं च यस्य पुत्रः एवं प्रकारेण विद्यते अत्र पुत्रपदं सर्वथा लाक्षणिकं भवति। अतः पुत्रः पुत्रपदेन उपलक्षणं भवति पौत्र प्रपौत्रस्य। त्रयः पुरुषाः अत्र पुत्रपदेन लक्षीभूताः भवन्ति। अत्र पुत्र पौत्र प्रपौत्राः एव क्रमानुसारम् उत्तराधिकारिणः भवन्ति। पूर्वस्य अभावे परपरवर्तिनः उत्तराधिकारसूत्रेण धनं प्राप्तुम् अर्हन्ति। अतः तत्तद्धने तेषां स्वत्वं जायते, स्वामित्वं च जायते। अतः यदि पुत्रो नास्ति पौत्रः अस्ति तर्हि पौत्र प्राप्नोति, पौत्रः यदि नास्ति प्रपौत्रः अस्ति तर्हि प्रपौत्रपि प्राप्नोति। अतः पुत्र पौत्र प्रपौत्राणाम् अभावे उत्तराधिकारः अन्यत्र गच्छति। अतः मनुस्मृतौ
बौधायन धर्मसूत्रे च अयं विषयः स्पष्टीक्रियते। पुत्रेण लोकान् जयति पौत्रेणानन्त्यमश्नुते अथ पुत्रस्य पौत्रेण वृद्धनस्याप्नोति विष्टपम्। अतः पत्नी यदा तद्धनं प्राप्नोति तदानीं किं स्यात्? आत्मा यदि भवति पुत्रः तर्हि पुत्रापेक्षया पत्नी दूरवर्ती संबंधिनी। अतः पत्नी भवति पुरुषस्य अर्धभागः, पुत्र संपूर्ण भागः। अतः पुत्रः प्रथमतया प्राप्नोति, पत्नी तदनन्तरं प्राप्नोति। बृहस्पति स्मृतौ उच्यते, तैत्तिरीय संहितायां च उच्यते, आम्नाये स्मृतितन्त्रे च लोकाचारे च सूरिभिः शरीरार्धं स्मृता जाया पुण्या पुण्य फले समा। अतः यदि संपूर्ण रूपेण विद्यमानः पुत्रः न वर्तते, पौत्रः न वर्तते, प्रपौत्रः न वर्तते, पत्नी एव तद्धनं प्राप्तुम् अर्हति। यतः पत्नी भवति तत्र उत्तराधिकारिणी, सा च अर्धमात्रा। अथ अर्धमात्र विशिष्टा जा पत्नी, पत्नीं परित्यज्य पुरुषः किमपि कर्म कर्तुं न शक्नोति, न धार्मिकं कृत्यं सम्पादयितुं शक्नोति, न वैधानिकं कर्म सम्पादयितुं शक्नोति। कात्यायन सौतसूत्रे अन्यत्र च पत्न्या सह द्रष्टव्यम् इति एकः मन्त्रो विद्यते। अनेन मन्त्रेण अयं विषयः स्पष्टः भवति यत् एकाकी पुरुषः किमपि कर्म कर्तुं न शक्नोति यदि पत्नी नास्ति। अतः पत्न्या सह मिलित्वा सकलं निखिलं कर्म कर्तुं स शक्नुयात्। अतः जीवद्दशायां पंचमहायज्ञादि स्मार्तकर्माणि एवं च अग्निहोत्रादीनि श्रौतकर्माणि स एव पत्न्या सह मिलित्वा कर्तुं शक्नोति। भारतीय वैदिक विधि विज्ञानानुसारम् एकः पुरुषः पत्न्या सह मिलित्वा पूर्णांगः भवति, एका स्त्री पत्या साकं मिलित्वा पूर्णांगा भवति। अतः केवलं पुरुषः न पूर्णांग, केवलं स्त्री न पूर्णांगा, उभयोः सम्मिलित व्यक्तित्वम् अत्र वैदिक विधि विज्ञानानुसारं स्वीक्रियते। अतः एको भागः, एकः अर्धभागः पुरुषः, द्वितीयः अर्धभागः पत्नी। अतः पतिपत्न्योर्मिलनेन एतत् कर्म कर्तुं शक्यते। अतः पतिकृतं पुण्यं पापं च द्विधा विभज्यते, उभाभ्यां मिलित्वा पुण्ये पापे च अधिकारिणौ भवतः। अयं विषयः प्रकारेण गच्छति। अनन्तरं च एक आगच्छति, यदा कश्चन जनः देवतायाः उद्देश्येन किञ्चित् द्रव्यं त्यजति, तस्मिन् समये स त्यागसमये कथयति एतत् न मम इति। अतः एतत् न मम इति कथनेन तस्मिन् तद्द्रव्यं देवतायाः उद्देश्येन त्यागात् पूर्वं वा कस्मैचित् जनाय दानात् पूर्वं तद्द्रव्यं तस्य आसीत्, तस्मिन् द्रव्ये तस्य स्वत्वं तिष्ठति स्म, तस्मिन् द्रव्ये तस्य स्वामित्वं तिष्ठति स्म। स्वत्व स्वामित्वयोर्मध्ये किञ्चित् पार्थक्यमस्ति। यदेतत् वैदिकम् उच्यते तदर्थं धर्मशास्त्रे अस्य व्यवस्था क्रियते। यदा कश्चन जनः किञ्चित् द्रव्यम् अर्जयति, अर्जिते द्रव्ये तस्य स्वत्वं जायते। अतः द्रव्येण साकं तस्य कश्चन सम्बन्धः स्थाप्यते, किन्तु स्वामित्व द्वारा तस्य द्रव्यस्य यथेच्छ विनियोगार्थम् अधिकारः आगच्छति। अतः स्वामित्वे सति अधिकार, स्वत्वे सति सम्बन्धः। सम्बन्धः अधिकारः एतद्द्वयं वस्तुतः द्विविधो विषयः। एकः सम्बन्धः, एकः अधिकारः। अधिकारः स्वामित्वेन आगच्छति, स्वत्वं सम्बन्धेन आगच्छति। अतः यदा कश्चन जनः द्रव्यं किञ्चित् अर्जयति, अर्जिते द्रव्ये यदि तत्त्वमस्ति अर्थात् स्वामित्वं नाम स्वातन्त्र्यमस्ति, स्वातन्त्र्ये सति स एव तद्द्रव्यं शक्नोति। अतः यदा देवतायाः उद्देश्येन द्रव्यत्यागः क्रियते, तस्मिन् समये देवतायाः उद्देश्येन द्रव्यत्यागात् पूर्वं तस्मिन् द्रव्ये स्वत्वं तस्य अवश्यं तिष्ठेत्।
स्वामित्वं च अवश्यं तिष्ठति, अन्यथा देवतायाः उद्देश्येन द्रव्यं त्यक्तुं स न शक्नुयात्। अतः एकं स्वत्वम् एकं स्वामित्वम् एतत् द्वयम् अस्माभिः प्राप्यते। किन्तु अत्र एकः विषयः स्पष्टीकर्तुम् इष्यते मया। स विषयः अयं, यदि कश्चित् द्रव्यं कस्यचित् जनस्य सकाशात् आनीय देवतायाः उद्देश्येन त्यजति, अथवा यदि कश्चित् जनः किञ्चित् द्रव्यं चोरयित्वा आनीय देवतायाः उद्देश्येन त्यजति, यदि कश्चन जनः कस्यचित् सकाशात् किञ्चित् द्रव्यं प्रसभं आनीय देवतायाः उद्देश्येन त्यजति, तर्हि त्यक्ते द्रव्ये वा त्यागानन्तरं तस्य यज्ञस्य तस्य कर्मणः यत् फलं तत् फलं कस्य भवेत्? जः द्रव्यस्वामी तस्य भवेत् अथवा जः कर्मस्वामी तस्य भवेत्। अत्र स्वामित्वं द्विविधम् आगच्छति। एकं भवति कर्मस्वामित्वम्, एकं भवति द्रव्यस्वामित्वं। जत्र कर्मस्वामित्वम् अस्ति, जः कर्म करोति स फलं लभेत, किन्तु जः कर्म कृतवान् स तु देवतायाः उद्देश्येन द्रव्यं त्यक्तवान्। यत् द्रव्यं स देवतायाः तत् द्रव्यं स न अर्जितवान्, स तु चोरयित्वा आनीतवान्, स तु प्रार्थयित्वा आनीय त्यक्तवान्, स तु प्रसभं गृहीत्वा त्यक्तवान्। तत्र तु स्वत्वं नास्ति, तत्र तु स्वामित्वं नास्ति। स्वत्वस्वामित्वयोः अभावेन यदा देवतायाः उद्देश्येन स द्रव्यं त्यजति, स कथं वा कथयितुं शक्नुयात् इदं न ममेति। तर्हि यदि स इदं न ममेति कथयेत्, स तु मिथ्या कथयेत्। अतः एतस्मिन् स्थले वस्तुगत्या कर्मणः फलं कस्य कृते आगच्छति? द्रव्यस्वामिनः कृते आगच्छति अथवा अस्मिन् विषये मीमांसा दर्शने एकम् अधिकरणमस्ति। तस्य नाम भवति लिप्साधिकरणं। लिप्सासूत्राणि कानिचन सन्ति। तत्र अयं निर्णयो जातः, यः कर्म करोति स फलं लभेत, एतत्तु निश्चितम्। अत्र वस्तुगत्या द्विविध विषयः आगच्छति। एकं भवति द्रव्यार्जनम्, एकं भवति देवतायाः उद्देश्येन द्रव्यत्यागः। तर्हि द्रव्यार्जनम् एकं कर्म, द्रव्यत्यागः अपरं कर्म। अतः नियमः विधयः भिन्नः। अतः द्रव्यं त्यजति, सबरं चोरयित्वा आनीय त्यजतु, सबरं उद्देश्येन द्रव्यत्यागस्य फलं स्वयं। तदर्थं तस्य दण्डभोगः अस्ति, तदर्थं तस्य प्रायश्चित्तम् अस्ति, किन्तु त्यागः कदापि पृथक् नैव भवितुमर्हति। एतस्मिन् स्थले देवतायाः उद्देश्येन द्रव्यत्यागः भवति कृत्यर्थ, द्रव्यस्य अर्जनं भवति पुरुषार्थ। अतः पुरुषार्थविषयः पृथक्, कृत्यर्थविषयः पृथक्। विधिविज्ञाने अयं द्विविधः विषयः। दायो लाभः क्रयो जयः प्रयोगः कर्मयोगश्च सत्प्रतिग्रह एव च। अतः अत्र उच्यते द्रव्यस्य अर्जननिमित्तं सप्तप्रकारकाः सन्ति। प्रथमतः उपायः भवति द्रव्यार्जननियमः। द्रव्यार्जननियमः प्रथमः भवति दायः। पितृप्रभृतीनां धनं यदा पुत्रप्रभृतयः प्राप्नुवन्ति, पुत्रप्रभृतयः तत्र दायादाः भवन्ति। तत्र दायः एकः वैदिकः विषयः। सोमयागे अयं विषयः प्रथमतया आगच्छति। ब्राह्मणाः सर्वस्मिन् समये तद्वारा पितृप्रभृतीनां धनेषु पुत्रप्रभृतीनाम् उत्तराधिकार आगच्छति। तत्र च स्वत्वम् आगच्छति, तद्धनं तेषां भवति। द्रव्यार्जन नियम अयं एकः वैधानिक आगमः। सप्त वित्तागमा धनस्य आगमः प्राप्तिः सप्तविधा भवति। पितृप्रभृतीनां सम्पत्तौ, पितृप्रभृतीनां धने, पुत्रप्रभृतीनां निकटवर्ती सम्बन्धवशात् उत्तराधिकारः। द्वितीय प्रकारः भवति लाभः। यदि केनचित् प्राप्तिः क्रियते
तर्हि तत्र तस्य प्राथमिकतया स्वामित्वम् आगच्छति, स्वत्वं च आगच्छति। अस्वामिकस्य द्रव्यस्य प्राप्ति तस्मिन् द्रव्ये प्राप्तुः स्वत्वम् उत्पद्यते, प्राप्यते, तर्हि विक्रेतुः तत्र स्वत्वध्वंसः भवति, क्रेतुः तत्र स्वत्वोत्पत्तिर्भवति। अतः विक्रेतुः स्वत्वध्वंस, क्रेतुः स्वत्वोत्पत्तिः, एतत् द्वयम् अस्माभिः प्राप्यते। विक्रय द्वारा स्वत्वध्वंस, क्रय द्वारा स्वत्वोत्पत्ति। अतः कृतस्य द्रव्यस्य देवतायाः उद्देश्येन तथा त्यागः क्रियते। सांसारिक सामाजिक लौकिक व्यवहारोपि अस्माभिः कर्तुं शक्यते। अनन्तरं च जयः, यदि कश्चन राजा किञ्चित् राज्यं विजित्य तदीयं धनं प्राप्नोति, तत्रत्य धने तस्य स्वत्वम् आगच्छति। इदानीन्तन समये कश्चन राजा नास्ति, इदानीन्तन समये तथा आक्रमणं नास्ति, किन्तु यदा कदाचित् अस्माभिः प्रतिस्पर्धितायाम् आत्मानम् उपस्थाप्य कश्चन संघर्षः क्रियते, तत्र अस्माकं विजयो भवति। विजयप्राप्ति पदार्थे अस्माकं स्वत्वं जायते, लॉटरी सिस्टम। तर्हि अत्र यदि अस्माकं स्वत्वं जायते तर्हि विजयप्राप्ते धने अस्माकं स्वत्वमस्ति, स्वामित्वं च अस्ति। तस्य द्रव्यस्य व्यवहारे अस्माकं सकलप्रकारकः अधिकारश्च अस्ति। अनन्तरं च भवति प्रयोगः। प्रयोगः नाम वृद्धिः। अस्माभिः किञ्चित् धनं मूलधनरूपेण स्वीकृत्य विनिवेशनं क्रियते। विनिवेशितस्य द्रव्यस्य धनस्य सकाशात् अस्माभिः काचित् वृद्धिः प्राप्यते। वृद्ध्यंसे अस्माकं किञ्चित् स्वत्वं जायते, किञ्चित् स्वामित्वं च जायते। अतः वृद्ध्यंसे यत् स्वत्वं यत् स्वामित्वं तस्य नाम भवति प्रयोगः। प्रयोगः एका प्रक्रिया। प्रयोग प्रक्रिया द्वारा मूलधन विनिवेश द्वारा अस्माभिः मूलधनस्य या वृद्धिः प्राप्यते। वृद्धि प्राप्ते धने अस्माकं स्वत्वं जायते, स्वामित्वं च जायते। अतः तस्य द्रव्यस्य धनस्य व्यवहारः कर्तुं शक्यते। अनन्तरं च कर्मयोग। अस्माभिः कर्म क्रियते, प्राप्यते। कर्म क्रियते, पारितोषिकं च प्राप्यते। कर्म क्रियते, मूल्यं च प्राप्यते। अतः कर्म कृत्वा अस्माभिः यत् धनं प्राप्यते वेतनरूपेण, पारितोषिकेन, मूल्यरूपेण, तस्मिन् द्रव्ये स्वामित्वं च जायते। अनन्तरं च भवति सत्प्रतिग्रह। सत्प्रतिग्रह कश्चन दाता ददाति, कश्चन दाता कश्चन प्रतिग्रहीता गृह्णाति। वैदिक व्यवस्थायां प्रतिग्रहे केवलं ब्राह्मणस्य धनार्जननिमित्तम् अपरः कश्चन उपायो नास्ति। अतः दाता कश्चित् यदि ददाति तर्हि ब्राह्मणाय एव ददाति। यदि कश्चन गृह्णाति प्रतिगृह्णाति तर्हि ब्राह्मणः एव गृह्णाति। अतः किन्तु ब्राह्मणाय दानं पुण्याय, किन्तु सामाजिक व्यवहारे लोक व्यवहारे कश्चन बन्धुः यदि अन्यस्मै बन्धवे किञ्चित् ददाति, उपहार रूपेण ददाति, दत्ते द्रव्ये स्वत्वम् अस्ति न वेति। दाता जां प्रक्रियाम् अवलम्ब्य द्रव्यं त्यजति। दाता जां प्रक्रियाम् अवलम्ब्य निर्दिष्टे काले त्यजति, स कालः वैधो न वा, सा प्रक्रिया वैधी न वा। एवं च यस्मिन् स्थाने तत् स्थानं वैधं न वा, यत् द्रव्यं ददाति तत् द्रव्यं ददाति। किन्तु प्रतिग्रहीतृकर्तृक द्रव्यस्वीकारः यदि असत् प्रतिग्रहः भवति तर्हि स्वत्वम् उत्पादयितुं नैव शक्नोति। अयं विषयः यथा वैदिकजागे तथा लौकिके कर्मणि अपि अस्माभिः प्राप्यते। अतः दातुः सत्वध्वंस, ग्रहीतुः स्वत्वोत्पत्ति। अनेन प्रकारेण सप्तविध द्रव्यार्जन प्रक्रिया, वित्तागम प्रक्रिया वर्तते वेदे एवं च धर्मशास्त्रे। एतदर्थम् एतैः उपायैः वा एतेषु उपायेषु विद्यमानेषु एकतरेण उपायेन अर्जितं धनं यदि अस्माभिः व्यवह्रियते तत्र अस्माकं स्वत्व स्वामित्व प्रसंगः आगच्छति। अयं विषयः एकः भिन्नः विषयः, स विषयः अनेन प्रकारेण आगच्छति। अनन्तरं च वस्तुगत्या यदा
यदि यदि कस्यचन जनस्य पुत्र नास्ति, पौत्र नास्ति, प्रपौत्र नास्ति, पत्नी नास्ति, तस्य धनम उत्तराधिकार सूत्र बलेन प्राप्नोति कन्या। कन्या भवति अपरिणीता, वस्तुगत्या दुहिता प्राप्नोति। दुहितृपदम विवाहित एवं च अविवाहित दुहितृपदम। अविवाहित दुहितृपदम सर्वथा कन्यापदेन उच्यते, किंतु दुहित यदा प्राप्नोति पितुः उत्तराधिकार बलेन, पितुः धने बलेन यदा धनं प्राप्नोति, तत्र दुहिता कदाचित् कदाचित् द्विविधा भवति। एका अपरिणीता दुहिता, अपरिणीता दुहितृपेक्षया परिणीत अपरिणीत दुहितुः स्वत्वम् अधिकं, यतः पितृता वर्तते। पतिकुलं गतवती दुहिता, अतः परिणीतायाः दुहितुः अपेक्षया अपरिणीतायाः दुहितुः स्वत्वाधिकार प्रसंगः वैध। अतः अपरिणीता दुहिता एव निखिलं धनं प्राप्नोति। यदि अपरिणीता दुहिता न वर्तते तर्हि परिणीता दुहिता तद्धनं प्राप्तुम् अर्हति। वस्तुगत्या पुत्रः अधिकरोति मातृधनं। तर्हि अनन्तरम् एकं प्रसङ्गम् अवतार्य अहम् उपसंहरामि एतद् वक्तव्यम्। अनन्तरम् अस्माभिः प्राप्यते यदि दुहिता नास्ति तर्हि पितरौ धनभाजौ भवतः। पितरौ इत्युक्ते अत्र तु द्वन्द्वसमासान्तं पदमस्ति। माता च पिता च पितरौ इति अस्माभिः प्राप्यते। यदि माता नास्ति तर्हि पितरौ इति यदा उच्यते तत्र पितृप्रातिपदिकम् अत्र अवशिष्टमस्ति, किन्तु वस्तुगत्या यदा अस्माभिः व्यासवाक्यं क्रियते माता च पिता च पितरौ इति उच्यते। अतः माता पिता अनयोर्मध्ये माता प्रथमतया धनं प्राप्नोति, तदनन्तरं पिता प्राप्नोति। मात्रा साकं सन्तानस्य सम्बन्धः, पित्रा साकं सन्तानस्य सम्बन्धः, अनयोर्मध्ये किञ्चित् पार्थक्यमस्ति। मात्रा साकं सम्बन्धः जायान्, पित्रा साकं सम्बन्धः लघियान् भवति। मात्रा साकं सम्बन्धः किमर्थं भवति न त्वक् मांसं रुधिरम् एतत् त्रितयं विधृत्य शरीर निर्माणं क्रियते, किन्तु अस्थि स्नायु मज्जा एतत्तु दूरवर्ती सम्बन्धं सम्पादयन्ति। कुतः? अस्थि स्नायु मज्जा शरीरस्य अभ्यन्तरे तिष्ठन्ति, किन्तु शरीरस्य सम्पूर्णम् अवयवं द्रष्टुं वयं पारयामः यदि मातृशक्तेः आधिक्यं वयं प्राप्नुमः। मातृशक्तेः तात्पर्यं भवति त्वक् मांसं रुधिरं च। एतदर्थं मातुः प्राथम्यं, पितुः तदनन्तरं, मात्रा साकं सन्तानस्य अधिकतर संबंधः, पित्रा साकम् अधिक न्यूनतर संबंधः। अस्मात् हेतु मात्रा साकं सन्तानस्य सांसारिक व्यवहारे गौरवम् अधिकं विद्यते। एतदर्थं पाणिनि यदा पितरौ इति पदं साधयति तदर्थं पितृप्रातिपदिकं पूर्वनिपातरूपेण स्थापयति। एतदर्थं एकं वचनं मनुस्मृतेः वर्तते, तत्र गौरव सहस्रेण पितृमाता गौरवेणातिरिच्यते। उपाध्यायात् दशाचार्य, आचार्याणां शतं पिता, सहस्रेण पितृमाता गौरवेणातिरिच्यते। उपाध्यायात् दशाचार्य, उपाध्यायापेक्षया दशभिः गुणैः अधिकतरः भवति आचार्य। आचार्य सकाशात् दशभिर्गुणैर्भवति पिता। पितुः सकाशात् सहस्रगुणैः अधिकतरा भवति माता। सहस्रेण पितृमाता गौरवेणातिरिच्यते। अस्मात् हेतु सांसारिक व्यवहारे विधि विज्ञान दृष्ट्या मात्रा साकं सन्तानस्य पितुसम्बन्धापेक्षया सम्बन्धस्य आधिक्यात् माता एव प्रथमतया धनं प्राप्नोति, पिता तदनन्तरं प्राप्नोति। विधि विज्ञानं सर्वस्मिन् समये पितुः अपेक्षया मातुः सम्बन्धम् अधिकतरं ज्ञापयति। अतः मात्रा एव सह सन्तानस्य सम्बन्धः अधिकतर भवति। अहं तु अधिककालं
नीत्वा नैव कथयामि यतो हि अत्र वैद्युतिक संयोगः अंतरा अंतरा विघटनं सृजति विषयस्य सम्यक् उपन्यासः अस्माभिः कर्तुं न शक्यते। अहम् एतदर्थं सर्वेषां कृते श्रोतॄणां कृते आयोजकानां कृते एवं च सहृदां कृते कुलपति महाभागानां च कृते धन्यवादं कृतज्ञतां च विज्ञाप्य विरमामि विस्तरात्। धन्यवादः। नमस्कारः।